Okay. Someone do the prayers, please. Sure, I can do that. Om Sahna Vavatu Sahna Bunatu Sahaviryam Karvavahai Tejasvina Vaditamastu Ma Vidvishawahai. Om Shanti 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 Hari Om Shri Gurubhyo Namah Hari Om. नमस्सर्वेभ्यः पुनरेकवारं मम स्क्रीन् शेर् करोमि अत्र दृश्यते चेत् कृपया वदतु आं दृश्यते अस्तु धन्यवादः पश्यामि। तर्हि अस्माकं विषयः इदानीम् अस्ति शत्रुप्रत्ययान्तानां प्रयोगः अस्य विषयस्य एतं विषयं वयं पूर्वमपि पठितवन्तः विस्तरेण न पठितवन्तः किन्तु अस्य विषयस्य परिचयः तु जातः एव इति मन्ये तर्हि इदानीं तस्यैव विषयस्य किञ्चित् विस्तारेण अध्ययनं कृत्वा अग्रे सरेमः अयम् अध्यायः तस्य तथैव एतस्मात् परं यः अध्यायः अस्ति अनयोः एताभ्याम् अध्यायाभ्याम् अस्य ग्रन्थस्य समाप्तिः भवति तर्हि अयं विषयः बहु रुचिकरः अस्य बहुवारं प्रयोगः दृश्यते सर्वत्र अस्माकं लौकिकव्यवहारे अपि भगवद्गीतायां तु उदाहरणानि अपि सन्ति यथा मया प्रेषितम् अस्ति अस्माकं वाट्साप् ग्रुप् मध्ये तर्हि पठिष्यामः तर्हि कश्चन पठनस्य आरम्भं करोतु पराग महोदय किं कारणं भवामि मूर्खः शत्रुप्रत्ययान्तानां प्रयोगः एतां कथाम् उच्चैः पठत भोजराजः धारानगरं प्रशासन् आसीत् परमधार्मिकस्य तस्य कीर्तिः दिशि दिशि प्रसरन्ति वर्धते कालिदासः अमरसिंहः घटकर्परः इत्यादयः महाकवयः स्वीयप्रतिभया भोजराजस्य सभायाः शोभां वर्धयन्तः आसन् कदाचित् भोजराजस्य पत्नी स्वीये अन्तः पुरे कयाचित् सख्या साकं सम्भाषणं कुर्वती आसीत् तदा भोजराज एक निमिषं पराग महोदय तर्हि एतावत्पर्यन्तं किं जातम् एकवारं वदतु स्वस्य भाषया धारानगरस्य राजा भोजराजः आसीत् परमधार्मिकस्य तस्य कीर्ति दिशि दिशि प्रसरन्ति परमधार्मिकस्य so I guess supreme he was very dharmic अयं राजा परमधार्मिकः परमधार्मिकः अस्ति तस्य कीर्ति सर्वत्र प्रचलित आसीत् तस्य सभायाः कालिदासः अमरसिंहः घटकर्परः what would be the word similar to those so कवयः आसन् एकदा भोजराजस्य पत्नी कयाचित् सख्या साकम् अर्थम् अहं न जानाति सः ओके सख्या सह सम्भाषणं अकरोत्
अकरोत् बहु उत्तमम्। अकरोत्। हा, उत्तमं। तर्हि अग्रे गोकुल महोदय। So I haven't heard about I've heard about Kalidas, but never heard about Amarsi and Gatkarpara. घटकर्पर, Are they very प्रायः looks like they are famous. आम् आम्, very famous? Yeah. अमरकोशस्य निर्माता एषः एव कविः वा न वा इति अन्वेष्टुं शक्नुमः। अमरकोशः इति नाम्ना एकः कोशः अस्ति इति, शब्दकोशः अस्ति इति प्रायः सर्वे जानन्ति एव इति मन्ये। तस्य प्रायः अयमेव कविः, किन्तु निश्चयेन न वक्तुं शक्नोमि। घटकर्परस्य विषये अहमपि किमपि न जानामि। द्रक्ष्यामः। उत्तमः प्रश्नः, अन्वेष्टव्यम्। हा, गोकुल महोदय। तदा भोजराजः सूचनां विनैव अन्तःपुरं प्रविशत्। सम्भाषणं कुर्वत्योः तयोः समीपं गन्तुम् अध्युक्तः च। दूरादेव आगच्छन्तं तं दृष्ट्वा शिष्टाचाराध्यक्षा महाराज्ञी मूर्खराजा आगम्यताम् इति अवदत्। अपमानितः महाराजः क्रुध्यन् ततः प्रतिनिवृत्तः। प्रतिव्रतायाः पत्न्याः व्यवहारमेव चिन्तयन् तस्याः वाक्यमेव स्मरणं सः खिन्नः जातः। कुतः सा एवम् अवदत् इति सः न अवगच्छत्। अवागच्छत्। अवागच्छत्। उत्तमम्। तर्हि एकैकं वाक्यं पठित्वा किं भवति इति चर्चयिष्यामः। भोजराजः पत्नी विना सूचना सः पत्न्याः अन्तःपुरे प्रविष्टवान्। आम्, प्राविशत्, प्रविष्टवान्। प्रविष्टवान्। Sorry, what did you say? किं गौरव महोदय? Bhojrajah Pravishtavan, right? भोजराजः प्रविष्टवान् विना सूचना। तं दृष्ट्वा महाराज्ञी मूर्खराजा आगम्यताम् इति अवदत्। महाराजः अपमानितः तत्र प्रतिनिवृत्तः। इत्युक्ते तथा प्रतिनिवृत्तः means he left the place. आम्। But he got mad and then he left the place, right? क्रुद्धः महाराजः अपमानितः क्रुद्धः महाराजः ततः प्रतिनिवृत्तः। सः चिन्तितवान् मम पत्नी पतिव्रताय पत्नी किं मम अपमानितवान्। उत्तमं, बहु उत्तमम्। एकवारं पठनेन एव एतं सर्वं ज्ञायते चेत् बहु उत्तमम्। अग्रे पठेम, तदनन्तरं चर्चयिष्यामः। वदतु गौरव महोदय। इत्युक्ते अवगमनम् इति पदं जानन्ति वा? अवगच्छतु, अवगमनम् इत्युक्ते किम्? बोधः। आमां, बोधः।
तत्र धातुः धातुः। सह एव गम धातुः अवगच्छति इत्युक्ते जानाति, अव उपसर्गयुक्तः गम धातुः बोध अर्थसूचकः। तर्हि अवगच्छति इत्युक्ते जानाति, अवागच्छत् इति तस्यैव लङ्गलकाररूपं भूतकालं सूचयति। धन्यवादः। गौरव महोदय अग्रे पठतु कृपया। अथ अन्ये द्युः सः प्रातः एव राजसभाम् आगत्य तत्र द्वारे एव तिष्ठन् आगच्छन्तम् एकैकम् अपि पण्डितम् आगम्यतां मूर्खः इति वदन् स्वागति कृतवान्। महाराजस्य विचित्रं स्वागत प्रकारं श्रुत्वा सर्वे पंडिताः विस्मिताः अभवन्। केचन दुखिताः, अन्ये केचन मौनिनः च सन्तः सभां प्राविशन्। महाराजस्य तस्य वचनस्य अभिप्रायः कः स्यात् इति ते सर्वे चिन्तयतः एव उपाविशन्, किन्तु एकोऽपि न अवगतवान्। तदा एव दूरात् आगच्छन्तः कालिदासं दृष्ट्वा ते सर्वे प्रमुदिताः अभवन्। भोजराजस्तु कालिदासमपि आगम्यतां मूर्ख इत्येव स्वागति कृतवान्। तर्हि किं किं जातम् अत्र एतावत्पर्यन्तं कथायाम्? प्रातः राजः राजसभा प्रति गतवान्। एक पंडितं तत् एक पंडितं वदतु आगम्यतां मूर्खम् इति श्रुत्वा सर्वे पंडिताः विस्मिताः अभवन्। विस्मिताः केचन दुखिताः, they were wondering what happened. उत्तमम्। केचन दुखिताः, केचन मौनिनः अभवत् इत्युक्ते meaning some were sad, some just didn't say anything. Mauninah, quiet. They stayed quiet because they were wondering what happened. Agree? Kintu ekokapi na avagatwan. Nobody came forward to say anything. No, avagatavan. Na jnatavan. Nobody understood. Yeah. Tada eva durat aganchantam Kalidasam drashtva te sarve pramuditaha abhavan. Pramuditaha meaning what? Mud dhatu, modah. Modakah janati? Modakah kim karoti? Modam ladati. Pramuditaha ityukte joyful. So looking at Kalidas, they were all joyful. Relieved, basically. He will solve the problem. Tari antimam vakyam kim सूचयति? Bhojarajastu Kalidas api agamyatam murkha ityetava swagati krutwan. इत्युक्ते? So Kalidas api does the same thing. No. Bhojarajah Kalidasam tells Kalidasa Kim that here comes another murkha, right? No. Come here. Agamyatam means let him come. Let you come, kind of. Yeah. So basically in simple words. Come in full. Come in full. Iti vadati raja. Sarvesham yatha sah vadati tathaiva Kalidasam api Bhojarajah agamyatam murkha
इति उक्त्वा स्वागतीकृतवान्। तर्हि किमर्थं राजा एतादृशः व्यवहारः करोति, एतादृशं व्यवहारं करोति? गौरंग महोदय। He's trying to solve the problem. When कथं? everybody called him, he was trying to put the blame onto Kalidas, saying that they didn't call me Murkha, they called Kalidas Murkha. न अत्र पराग Right महोदय behind him, right? न तथा नास्ति. No, I think he's. I mean, either he's संस्कृतभाषा projecting प्रयत्नं करोतु. भोजराजः कदाचित् तस्य पत्न्याः व्यवहारः influence. I mean, because of her, सा how he's doing the same thing that she did to him, basically. सत्यं. किमर्थं? किमर्थं भोजराज विना सूचना विना प्रवेशं कृतवान्? न अत्र भवान् राजा he feels that the others are also without invitation they are coming in, or प्रायः so maybe to maybe get an answer from people. स प्रायः न जानाति किमर्थं मम पत्नी एतादृशं वाक्यम् उक्तवती. मम दृष्ट्वा मम पत्नी तु पतिव्रता, पतिव्रता मम पत्नी किमर्थम् एतादृशं व्यवहारं कृतवती इति भोजराज्ञः प्रश्नः, भोजराजस्य प्रश्नः. प्रायः तस्य मनसि एतादृश प्रश्नः अस्ति. तस्य समाधानं कथं प्राप्तुं शक्नोति सः? एतादृशं व्यवहारं यदि अहमपि करोमि, मम सभायां ये पंडिताः सन्ति तस्मान् प्रति एतादृशं व्यवहारं करोमि चेत् यदि ते किमपि न वदति तर्हि पश्यामि एतादृशं व्यवहारं कृत्वा तेषां प्रतिक्रिया का अस्ति इति. तत्र एव प्रायः प्रश्नस्य समाधानं भवति इति तस्य मनसि किञ्चित् अस्ति. यथा वयमपि कुत्रचित् नूतनप्रदेशे यदि गच्छामः, नूतनप्रदेशं, तत्र एतादृश व्यवहारः अस्ति, न ज्ञात्वापि वयमपि तथैव कुर्मः खलु. सर्वे हेलो वदन्ति चेत् वयमपि हेलो एव उक्तवन्तः. किमर्थं हेलो वक्तव्यं वयं न जानीमः. सर्वे परस्परं हेलो वदति, हसति च, तथैव वयमपि हेलो उक्त्वा हसितवन्तः. अर्थं तु न ज्ञातवन्तः. तथैव अत्रापि तस्य मनसि प्रश्नः अस्ति. तर्हि अग्रे किं भवति द्रक्ष्यामः. पराग महोदय पठतु अग्रे. तत् श्रुत्वा कालिदासः झटिति एवम् अपृच्छत्, खादन् न गच्छामि हसन् न भाषे, गतं न शोचामि कृतं न मन्ये. द्वयोस्तृतीयो न भवामि राजन्, किं कारणं भोज भवामि मूर्खः इति. अहं खादन् न गच्छामि हसन् सम्भाषणं न करोमि, यत् गतं तद्विषये शोकं न करोमि, यत् कृतं तद्विषये पुनः पश्चात्तापं न करोमि. एकान्ते सम्भाषणं कुर्वतोः द्वयोः मध्ये न प्रविशामि. एवं स्थिते केन कारणेन अहं मूर्खः भवामि. कालिदासस्य प्रश्नेन एव राजा स्वीयं दोषम् अवागच्छत्. सः तं भृशम् अभ्यनन्दत्, तस्मै उपयनानि च अददात्. एतस्यां कथायां स्थूलाक्षरैः मुद्रितानि सर्वाणि पदानि शत्रुप्रत्ययान्तानि सन्ति. तर्हि समाधानम् अस्ति वा प्रश्नस्य? खादन् न गच्छामि हसन् न भाषे, गतं न शोचामि कृतं न मन्ये. द्वयोः स्तुति
यो न भवामि राजन् किं कारणं भोजं भवामि मूर्खः. Yeah, I think the punchline is the ekante ekante sambhashanam kurvato dvayoho madhye na pravishyam. I think that's what he did. Right? He's asking, right? No, that's what he did when he entered his wife's palace without asking, and he interfered in their conversation. So Kalidas is saying, I didn't do that. I didn't do all these things. Then why are you calling me a murkha? Right. So I think he did a mistake, and So these are the different things which are worthy of being a murkha. Tadapi asti. So he gave more knowledge. Khadan gachhami murkha asti. Hasan sambhashanam Hasan sambhashanam karomi saha murkha asti. Gatam yad gatam tad vishaye shokam saha karoti. Na karoti. Or whoever does that, that's also murkha. So Satyam yah karoti. Chaturtham yah karoti. Yat krutam tad vishaye punah paschatapam karoti. Yat krutam tad vishaye. So whatever has happened, tad vishayam paschatapam. So regretting something that has already happened. Paschatapam karoti. Saha murkha. Ekante dvayo madhe dvayo संभाषणं कुर्वतोः तद मध्ये सः यः प्रविशति सः मूर्खः. तर्हि कति कारणानि आहत्य? 1 2 3 4 5 6 पञ्च एव खलु. 5 खादन्न गच्छामि संभाषणं करोमि. खादन्न गच्छामि. हसन्न संभाषणं करोमि. गतं तद्विषये शोकं न करोमि. 3 कृतं तद्विषये पश्चात्तापं करोमि. 4 5 5. तर्हि भवतः गणना मराठी भाषायामेव भवति मया सदृश. 3 इति. अस्तु, तर्हि एषा कथा अत्र प्रायः कथा अत्र एव, कथायाः समाप्तिः अत्र एव अस्ति. बहु उत्तमा कथा. तर्हि कथायाः प्रायः सीक्रेट् पञ्च् किमपि नास्ति. एतादृशव्यवहारः भवति चेत् तत्र मूर्खता इति उक्तं कालिदासेन. अस्माकं विषये किमस्ति अत्र पश्यन्तु. अत्र प्रसङ्गः कः अस्ति? राज्ञः पत्न्याः काचित् सखी, पत्नी सख्या साकं सम्भाषणं करोति इति एकः प्रसङ्गः. तस्मिन् प्रसङ्गे राजा प्रविशति खलु. तर्हि एकस्मिन् एव समये यदि बह्व्यः क्रियाः भवन्ति तर्हि तत्र शत्रप्रत्ययस्य प्रयोगः भवति इति वक्तुं शक्नुमः. तत्रापि नियमः अस्ति. एकेनैव कर्त्रा सर्वं कार्यं भवति चेदेव शत्रप्रत्ययः. तस्य विषये पूर्वमपि वयं दृष्टवन्तः. पुनरेकवारं वदामि. यत्र यत्र स्थूलाक्षरैः दत्तानि पदानि सन्ति तानि वाक्यानि दृष्ट्वा शत्रप्रत्ययस्य विषये चर्चां कुर्मः. प्रथमं वाक्यमेव भोजराजः धारानगरं प्रशासन् आसीत्. अस्मिन् वाक्ये कति क्रियाः सन्ति? प्रश्नः स्पष्टः वा? अस्मिन् वाक्ये कति क्रियाः इति प्रश्नः. शासति असति. आम्, बहु उत्तमं.
शास्ति अस्ति इति क्रियाद्वयम्। शासनं करोति सुलभतया वदामः चेत् तथैव सः अस्ति अपि क्रियाद्वयम्। एक एव भोजराजः प्रशासनं करोति सः अस्ति च। तर्हि भोजराजः प्रशासन् आसीत् इति अत्र उक्तमस्ति। अत्र किं भवति? मुख्य क्रिया का अस्ति? अत्र आसीत्। अत्र कथासु सर्वत्र लङ्लकारस्य प्रयोगः बहुत्र दृश्यते। तर्हि एषा कथा लङ्लकारस्य पुनरभ्यासनार्थमपि बहु समीचीना दृश्यते। यथा आसीत्, आसन्, अवागच्छन् एतादृशानि पदानि बहुत्र दृश्यन्ते। अत्र दर्शयामि पुनरेकवारं। यत्र स्पष्टं खलु? तर्हि अत्र किमस्ति? प्रशासन् इति भोजराजः अस्य विशेषणम्। कीदृशः भोजराजः? प्रशासन् भोजराजः। एतादृशं चिन्तनं भवतु। कीदृशः भोजराजः? प्रशासन् भोजराजः। किं प्रशासन्? कं प्रशासन्? धारानगरं प्रशासन्। आम्। तर्हि धारानगरं पदं प्रशासन् पदेन अन्वेति। इत्युक्ते धारानगरं पदस्य सम्बन्धः प्रशासन् पदेन सह। साक्षात् यदि अत्र पार्सिङ्ग् कुर्मः तर्हि किं किं भवति? भोजराजः कर्ता। कीदृशः भोजराजः? तस्य विशेषणं प्रशासन्। किं प्रशासन्? धारानगरं प्रशासन्। तर्हि प्रशासन् भोजराजः क्रियापदं किम्? आसीत्। तादृशमेव। तर्हि सः एव राजा क्रियाद्वयं करोति। अत्र प्रथमा क्रिया प्रशासनं करोति, द्वितीया क्रिया सः अस्ति एव। तर्हि युगपत् कार्यद्वयं करोति। तर्हि या मुख्य क्रिया अस्ति तस्याः क्रियायाः उल्लेखः साक्षात् क्रियापदेन सूचितं क्रियापदेन भवति। या गौणक्रिया इत्युक्ते या मुख्यक्रिया नास्ति इति चिन्तयितुं शक्नुमः। तादृशः बहु व्याकरणदृष्ट्या किं वक्तव्यम् इत्यस्य विषये चिन्ता मास्तु। या अन्या क्रिया अस्ति गौणक्रिया इति चिन्तयतु। तस्य पदरूपेण कर्तुः विशेषणरूपेण उल्लेखः भवति। एतादृशं क्रियं स्पष्टं वा एतावत्? अग्रे अपि द्रक्ष्यामः। प्रायः तेन इतोपि स्पष्टता भवति। परमधार्मिकस्य तस्य कीर्तिः दिशि दिशि प्रसरन्ती वर्तते। एतस्मिन् वाक्ये कर्ता कः? क्रियापदं किं? तत्र आरम्भं कुर्मः। वर्धते। वर्धते इति क्रियापदं। वर्धते इति क्रियापदं तस्य कः अर्थः? वर्धनं भवति, ग्रोस्। सत्यं। तर्हि किं वर्धते इति पृष्ट्वा अस्य वाक्ये कर्ता कः इति ज्ञातुं शक्नुमः। तर्हि कः वर्धते? किं वर्धते? बहु उत्तमं। कीर्तिः वर्धते। तर्हि एतस्मिन् वाक्ये कर्ता कः? कीर्तिः। तदनन्तरं कस्य कीर्तिः? तस्य। कीदृशः सः? परधार्मिकः सः। एतत् बहु किञ्चित् आगन्तुं शक्नोति, तस्य विषये चिन्ता मास्तु। साक्षात् क्रियापदं वर्धते, कर्ता कीर्तिः। एतत् स्पष्टं? कुत्र वर्धते? दिशि दिशि इत्युक्ते बहुषु दिक्षु इति वक्तुं शक्नुमः। सर्वत्र। प्रसरन्ति इति अन्यत् एकं पदम्। तत्पदं किं? तत्र साक्षात् क्रिया अस्ति। सृधातुः सरति, सर्पः, संसारः, एतानि सर्वाणि पदानि सृधातोः एव आगतानि। तर्हि सृधातुः सरन्ति, उपसर्गः प्रकर्षेण सरन्ति, प्रसरन्ति। तर्हि अत्र क्रिया अस्ति। कर्ता कीर्तिः, अत्र क्रियाद्वयं। प्रसरणं, वर्धनम् इति क्रियाद्वयम्। प्रसरणम् एक्स्पेन्शन्, वर्धनं ग्रोयिङ्ग्। तर्हि अत्र क्रियाद्वयम्। मुख्यक्रिया का इति वक्तुं शक्नुमः? वर्धनं। गौणक्रिया प्रसरणं। प्रसरणं कस्य? कीर्तेः एव।
यः कर्ता तस्य एव कर्तुः क्रियाद्वयम् प्रसरणं वर्धनं च वर्धनं क्रिया साक्षात् क्रियापदेन सूचितं भवति प्रसरण क्रिया या क्रिया अपि अत्र युगपत् भवति तस्याः क्रियायाः अत्र शत्रन्तपदेन सूचना भवति स्पष्टं तर्हि कीदृशी कीर्तिः प्रसरन्ती कीर्तिः स्पष्टं कीदृशी कीर्तिः प्रसरन्ती कीर्तिः कुत्र प्रसरन्ती दिशि दिशि तस्य विषये चिन्ता मास्तु यथा अत्र प्रशासन भोजराजः आसीत् प्रसरन्ती कीर्तिः वर्तते दिस् पार्सिंग इज इम्पोर्टेंट क्रियाद्वयं तत्र तयोः मध्ये मुख्यक्रिया का सा क्रिया क्रियापदेन सूचिता भवति गौणक्रिया का सा क्रिया शत्रन्तपदेन सूचिता भवति इति मुख्यः नियमः व्याकरणदृष्ट्या अस्माकं लक्ष्यं तत्र अस्ति अग्रिमे एतावत् स्पष्टं तस्य विषये प्रश्नः नास्ति अग्रिमे वाक्ये क्रियापदं किं झटिति सरेम अग्रे एतत् स्पष्टं चेत् झटिति अग्रे सप्तुं शक्नुमः आसन् उत्तमं कर्ता कः अस्मिन् वाक्ये यानि पदानि सन्ति तेषु पदेषु एकमेव पदं कर्ता इति वक्तुं शक्नुमः महाकवयः बहु उत्तमम् आसन् इति क्रियापदं तर्हि के आसन् महाकवयः तर्हि कर्ता महाकवयः इति स्पष्टं चेत् अनन्तरं कालिदासः अमरसिंहः कटकर्परः इत्यादयः एतत् सर्वं महाकवयः इत्यस्य विशेषणम् खलु तस्य विषये चिन्ता मास्तु मेन फोकस शुड बी वेयर क्रियापदम् आसन् कर्ता महाकवयः तदनन्तरम् अत्र सः एव कर्ता महाकवयः यद्यपि अत्र बहुवचनमस्ति अहं कर्ता एव वदामि अत्र सुलभता भवति इत्यस्मात् कारणात् महाकवयः अस्मिन् वाक्ये कर्ता क्रियापदम् आसन् तर्हि सः एव कर्ता क्रियाद्वयं करोति ते क्रिये वर्धनं शोभामिति अनन्तरं वर्धनं तथैव भवनम् इति वक्तुं शक्नुमः आसन् इति क्रियापदं वर्धनं तर्हि वर्धनम् इति गौणक्रिया वर्धयन्तः कीदृशाः महाकवयः इति प्रश्ने सति उत्तरं वर्धयन्तः महाकवयः इति वक्तुं शक्नुमः स्पष्टं तर्हि केवलं त्रीणि पदानि वदामः चेत् प्रशासन भोजराजः आसीत् प्रसरन्ती कीर्तिः वर्धते वर्धयन्तः महाकवयः आसन् that's where our focus should be other terms are just supplying more meaning clear तर्हि अत्र पश्यन्तु प्रशासन भोजराजः तस्य लिङ्गः कः वचनं किम् सुलभः प्रश्नः भोजराजः इत्यस्य पदस्य लिङ्गः कः पुल्लिङ्गः स्त्रीलिङ्गः पुल्लिङ्गः वचनं किम् एकवचनं तर्हि वयं जानीमः विशेषणस्य यल्लिङ्गं यद्वचनं या च विभक्तिः विशेषणस्यापि तथैव तर्हि अत्र विशेषस्य अत्र विशेष्यः भोजराजः विशेषणं प्रशासन विशेषस्य लिङ्गः पुल्लिङ्गः विशेषस्य वचनम् एकवचनं विशेषस्य विभक्तिः प्रथमा विभक्तिः तस्मात् कारणात् प्रशासन इत्यस्य पदस्यापि लिङ्गः पुल्लिङ्गः वचनम् एकवचनं विभक्तिः प्रथमा विभक्तिः यदि भोजराजः इत्यस्य स्थाने अहं बहुवचनपदम् उपयुज्य वदामि चेत् किं भवति तत्र भोजराजः इत्यस्य राजा किं भवति राज्ञः वा राजन् न राजन् प्रायः राज्ञः
तत्रापि किं भवति, अस्य भोज इति समस्तपदं भोजराजः इत्यत्र अकारान्त पुल्लिङ्गवत् चलति अथवा नकारान्त पुल्लिङ्गवत् चलति इति द्रष्टव्यम्। अस्माकं तत्र अस्माकं लक्ष्यं भिन्नम् अस्ति, तस्मात् कारणात् अहं शिक्षकः इति चिन्तयन्तु, आचार्यः इति चिन्तयन्तु। लेट्स् सिम्प्लिफाई आवर कन्वर्सेशन। आचार्यः धारानगरं प्रशासन् आसीत् इति वाक्यं चिन्तयन्तु, तत्र न दोषः, स्पष्टम्। यदि बहवः आचार्याः सन्ति चेत् किं भवति, आचार्याः धारानगरं किं वदामः अग्रे, प्रशस्यन्ति प्रशस्यन् चिन्तयन्तु। अत्र to simplify, instead of raja I am using acharya, tasya विषये कोऽपि शङ्का नास्ति, अन्वेषणम् आवश्यकं, क्षम्यताम्। आचार्यः प्रशासन् इत्येव वदामि, धारानगरम् इत्यस्य आवश्यकता नास्ति। प्रशासन् आसीत् इत्यत्र एतस्मिन् वाक्ये कश्चन दोषः अस्ति वा न वा? नास्ति खलु, नास्ति। तर्हि आचार्य इत्यस्य स्थाने अहं यदि आचार्याः वदामि तर्हि किं भवति इति मम प्रश्नः। प्रथमं तु आसीत् इत्यस्य स्थाने किम्, आसन्। उत्तमं, तावदेव, आसन्, स्पष्टम्। आसीत् एकवचनम्, आसन् बहुवचनं। प्रशासन् इति आचार्यः पदस्य विशेषणं खलु, तर्हि अत्र आचार्यः एकवचनं, प्रशासन्तः। उत्तमं, प्रशासन्तः। भवान् भवन्तौ भवन्तः, प्रशासन्तः, स्पष्टं, तावदेव। प्रशासन्त इत्यस्य का विभक्तिः? प्रथमा विभक्ति, स्पष्टम् एतावत्पर्यन्तं। बहुवचनं, पुल्लिङ्गः, तावदेव। यदि अहम् अत्रैव वदामि आचार्यं पश्यामि, I'll cover a few topics right here with this example, then it will flow easily. Aham acharyam pashyami. अस्मिन् वाक्ये दोषः अस्ति वा? नास्ति खलु। आचार्यः इत्यस्य स्थाने द्वितीयविभक्त्यन्तम् आचार्यं। तर्हि कीदृशम् आचार्यम् अहं पश्यामि? प्रशासन्तं, भवन्तं। एतत् स्पष्टं वा? If we got this, then lot of things will be simple. प्रशासन आचार्यः, अहं प्रशासन्तम् आचार्यं पश्यामि, स्पष्टं। यदि तत्र बहवः आचार्याः सन्ति चेत् किं भवति, अत्र आचार्य इत्यस्य स्थाने द्वितीया विभक्ति बहुवचनं, रामः रामौ रामाः, रामं रामौ, रामान्, तर्हि आचार्यान्, 2.3 तर्हि अत्र किं भवन्ति, प्रशासन्तं। भवान् भवन्तौ जानन्ति वा, स्मरन्ति वा? भवन्तं भवन्तौ, भवतः। षष्ठी एकवचन, द्वितीय बहुवचन समानं भवति। 6.1 2.3 in most cases हलन्त पदेषु सर्वत्र समानं भवति खलु। तर्हि अत्र किं भवति, प्रशासतः। Everybody remembers, you take anything from Shabda Manjari, halanta, I'll just quote randomly here. Pullinga Vishye, halanta Pullinga.
Rajan is different though. Rajan is different. No, I Rajan think also, this rule is not different. Rajan is the same. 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 Rule is same. Rajnyah, Rajnyah. Rajnya. Yeah. Correct. Take Surat. Surat, Suradau, Suradaha. 38. The previous page, just from Raja. Yeah. What happens there? Dvitiya Bahuvachan? Suradaha. Suradaha. Surada. Shashti Ekavachanam. Panchami Ekavachanam api samanam khalo. Suradaha. Spashtam? Tasmat Purvam Marut. 34. Yeah. Everybody has Shabda Manjari handy? Generally. Yes. Marut Yeah, kim bhavati? Maruta. Marut Marutau Marutah Prathama. Dvitiya Marutam Marutau Marutah. तथैव पंचमी षष्ठी एकवचनं मरुतः स्पष्टं सर्वत्र प्रायः द्वितीया बहुवचनं पंचमी एकवचनं षष्ठी एकवचनं रूपाणि समानानि एतत् स्पष्टं तथैव यदि अहं वदामि आचार्येण उक्तम् आचार्येण किमुक्तं वदतु किमपि वाक्यम् उक्तं चलो श्लोकम् उक्तं वेरी गुड श्लोकम् उक्तं श्लोकः उक्तः भवति अस्तु तर्हि अत्र श्लोकः इति पुल्लिङ्गः खलु वाक्यमिति नपुंसकलिङ्गः श्लोकः पुल्लिङ्गः तर्हि श्लोकः उक्तः अस्मिन् वाक्ये दोषः अस्ति वा नास्ति खलु श्लोकः उक्तः केन आचार्येण कीदृशेन आचार्येण मरुत् पदं पश्यतु कमपि पदं पश्यतु भवान् पदं पश्यतु तृतीया विभक्तौ किं भवति सिद्धेन आचार्येण न नकारान्त पदं खलु प्रशासन् प्रथमा विभक्ति एकवचन रूपं प्रशासन् तस्य प्रातिपदिकं प्रशासत् यथा भवत् मरुता मरुता तर्हि अत्र प्रशासता उत्तमं प्रशासता भवता इति वदामः खलु भवता किम् उक्तम् take any of the halanta pulling you will find that tritiya ekavachanam ending is ta प्रातिपदिकं यद् अस्ति तत्र आ इति स्थापयतु प्रशासत् इति प्रातिपदिकं यथा भवत् प्रातिपदिकं प्रशासन् प्रशासन्तौ प्रशासन्तः तृतीयायां प्रशासता सत्यं are you catching up so there is nothing new you are basically revising your halanta pullinga over here प्रशासता आचार्येण श्लोकः उक्तः यदि एकस्य आचार्यस्य स्थाने अत्र बहवः आचार्याः सन्ति चेत् आचार्यैः श्लोकः उक्तः एकमेव श्लोकः इति चिन्तयतु instead of many acharyas telling multiple shlokas आचार्यैः श्लोकः उक्तः just for simplification स्पष्टम् अत्र कोऽपि दोषः नास्ति कीदृशैः आचार्यैः किं भवति हलन्त पदानां तृतीया विभक्ति बहुवचने किं भवति प्रशासद्भिः बहु उत्तमं प्रशासद्भिः भिः आकरत् सर्वत्र भिः इति प्रत्ययः एकस्मिन्नेव स्थाने आगच्छति खलु तृतीया बहुवचनं हलन्तपदेषु तर्हि प्रशासत् तस्य तकारस्य दकारः भवति सन्धिं भूत्वा तर्हि प्रशासद्भिः आचार्यैः श्लोकः उक्तः स्पष्टम् एतावत् अन्यासु अपि विभक्तिषु एषा एव प्रक्रिया स्पष्टम् एतत् स्पष्टं चेत् अग्रे बहु सुलभतया सर्वं स्पष्टं भवति अन्यः एकः विषयः अस्ति अत्र एव वदामि तेन
आचार्यः इत्यस्य स्थाने आचार्या इति चिन्तयतु। आचार्य इत्युक्ते किम्? कः भेदः? आचार्यः आचार्या स्त्रीलिङ्गं पदं, स्त्रीलिङ्गः अत्र। प्रशासन् इत्यस्य स्थाने अत्र किं भवति? प्रशासन्ति, प्रशासन्ति आसीत्। दीर्घ इकारः, ह्रस्व नास्ति। प्रशासन्ति दीर्घ आसीत् इति भवति। एतद् अन्यः विषयः। स्पष्टम्? आचार्या तर्हि प्रशासन्ति कीदृशं पदं? भवति। यथा भवान् भवति इति वदामः खलु, भवति इति ईकारान्त नदीपदवत्, नदीवत् ईकारान्त पदम्। नदी इत्यस्य यानि रूपाणि सन्ति तावदेव अस्यापि रूपाणि। प्रशासन्ति प्रशासन्त्यौ प्रशासन्त्यः, नदी नद्यौ नद्यः, अन्यानि रूपाणि समानानि एव, नदीवत्। स्पष्टम्? एतत् स्पष्टं चेत् अत्र पश्यन्तु। परमधार्मिकस्य तस्य कीर्तिः। कीर्तिः कीदृशं पदं? कः लिङ्गः? स्त्रीलिङ्ग। स्त्रीलिङ्गः। तस्मात् कारणात् प्रसरन्ति वर्धते। यदि कीर्तिः इत्यस्य स्थाने अन्यत् पदं पुल्लिङ्गवत् शौर्यः इति वर्तते। शौर्यः इत्युक्ते किम्? शौर्यं प्रसरन्। ब्रेवरी पुल्लिङ्गपदं। तर्हि अत्र किं भवति? प्रसरन्। यदि स्पष्टं वा? शौर्यः, शौर्यः वर्धते। कीदृशः शौर्यः? कथं वर्धते? क्रियाद्वयं। तर्हि शौर्यः प्रसरन् वर्धते, किन्तु कीर्तिः प्रसरन्ती वर्धते। प्रसरन्ती ईकारान्त दीर्घ उच्चारणसमये अपि अवधेयं। वर्धते क्रियापदस्य तु लिङ्गानुगुणं किमपि परिवर्तनं नास्ति, वयं जानीमः। वचनपुरुष लकारानुगुणं परिवर्तनं भवति, किन्तु लिङ्गम् अनुसृत्य क्रियापदस्य रूपं न परिवर्तते इति वयं जानीमः। सः गच्छति, सा गच्छति, तत्र न कोऽपि भेदः। किन्तु विशेषणं, विशेषणस्य परिवर्तनमस्ति खलु। सुन्दरः बालकः गच्छति, सुन्दरा बालिका गच्छति। गच्छति यथा पूर्वं, किन्तु सुन्दरः बालकः, सुन्दरा नो चेत् सुन्दरी बालिका। सत्यं? तर्हि सुन्दरः विशेषणस्य परिवर्तनं भवति। गच्छति इति क्रियापदस्य परिवर्तनं लिङ्गम् अनुसृत्य न परिवर्तते। स्पष्टं? यतोहि प्रसरन् विशेषणमस्ति। यद्यपि प्रसरन् इति पदं क्रियां सूचयति, क्रियां बोधयति, अत्र प्रसरन् इति न क्रियापदं किन्तु कर्तुः विशेषणं। विशेषणस्य विशेषम् अनुगुणं परिवर्तनं तु भवति एव इति वयं जानीमः। तस्मात् कारणात् यद्यपि वर्धते इत्यस्य स्थाने अत्रापि वर्धते एव, प्रसरन् इत्यस्य स्थाने प्रसरन्ति इति पदम् उपयुज्यामः। स्पष्टं? प्रसरन्ति इति अस्ति चेत्, यदि कीर्तिः इति एकवचनं, अहं वदामि कीर्तयः इत्युक्ते तस्य बहुवचनं। तस्य वर्धते इत्यस्य स्थाने किं भवति? वर्धन्ते। उत्तमं, वर्धन्ते। कीर्तयः वर्धन्ते। कीदृश्यः कीर्तयः कथं वदामः? प्रसरन्ति इत्यस्य स्थाने किम्? प्रसरन्त्यः। नदी इत्यस्य किं भवति? नद्यः। नद्यः। नदी इत्यस्य स्थाने बहुवचने किं? नद्यौ इति द्विवचनं। नद्यौ नद्यः। क्षम्यताम्। प्रसरन्त्यः। अत्र किं भवति? नद् इति स्थापयतु, इकारस्य स्थाने यः आगच्छति। सत्यं? नदी इत्यत्र किम् अस्ति? नद् ईकारः खलु। तर्हि अत्र यत् नद् अस्ति तस्यैव अत्रापि प्रयोगं भवतु, नद्।
ईकारस्य स्थाने यः इति स्थापयतु। सिंपल पैटर्न। यदि अत्र प्रसरन्ति अस्ति चेत् प्रसरन् प्रसरन्त ई तथा वक्तुं शक्नुमः खलु। प्रसरन्त तदनन्तरम् ई इति एकवचनं, यः स्थापयामि चेत् बहुवचनं। स्पष्टं? सिंटैक्स इज क्लियर, राइट? तर्हि आहत्य किं भवति? प्रसरन्त्यः। Even if it looks compound, it is not much really. Syntactically it's very straightforward. प्रसरन्ति अन्तिमस्य ईकारस्य स्थाने यः इति स्थापयित्वा प्रसरन्त्यः इति वक्तुं शक्नुमः। तर्हि प्रसरन्त्यः कीर्तयः वर्तन्ते। तथैव अन्यासु विभक्तिषु अपि प्रसरन् कीर्तिः, प्रसरन्तीं कीर्तिं स्मरामि, कीर्तिं स्मरामि इति वदामि। प्रथमं वाक्यं कीर्तिं स्मरामि, ऐ एम रिमेम्बरिंग द कीर्ति। कीदृशी कीर्ति? कीर्तिः प्रसरन्ती कीर्ति खलु। तर्हि द्वितीयविभक्त्यां किं भवति? प्रसरन्तीं, यथा नदीं, प्रसरन्तीं कीर्तिं स्मरामि। तादृशम् अन्यासु विभक्तिषु अपि तादृशम्, न कोऽपि तत्र क्लेशः। तर्हि अत्र किं भवति? कीर्तिः प्रसरन्ती, प्रथमा विभक्ति रूपाणि। अत्र महाकवयः वर्धयन्तः, भवान् भवन्तौ भवन्तः, प्रसरन् प्रसरन्तौ प्रसरन्तः। एकमेव कविः अस्ति चेत् किं भवति? अत्र गोकुल महोदय वदतु। केवलं कालिदासः अस्ति चेत् कालिदासः महाकविः, अत्र अनयोः पदयोः परिवर्तनं किं भवति? वर्धन। वर्धयन्। वर्धयन्। हाँ, आसन् इत्यस्य स्थाने आसीत्। आसीत्। Okay, the Bhojaraja, same as first sentence. Exactly. तर्हि कालिदासः महाकविः वर्धयन् आसीत्। कालिदासः नरसिंहः घटकर्परः महाकवयः वर्धयन्तः आसन्। स्पष्टं? प्रथमा विभक्ति. So here probably we're very rarely looking at other vibhaktis, but same thing. Agrimam अत्र क्रियापदं किम्? So we can only pick the main words now and move on, right? वाक्ये कुर्वती आसीत्। हाँ, आसीत् इति क्रियापदं। क्रियापदं किम्? आसीत्। कर्ता कः? पत्नी। पत्नी कुर्वती आसीत्। तावदेव। पत्नी कुर्वती आसीत्। कुर्वती इति किमर्थं? स्त्रीलिङ्गपदं। यदि अस्य स्थाने पुत्रः अस्ति चेत् किं भवति? पुत्रः कुर्वन्। कुर्वन्। प्रसरन् प्रसरन्ति, किन्तु कुर्वन् तत्र नकारः नास्ति। कुत्रचित् स्त्रीलिङ्गे नकारः नास्ति, केवलं तकारः। कुर्वती कुत्र अस्ति कुत्र नास्ति अस्य विषये सूत्राणि सन्ति, बहु किञ्चित् वक्तव्यम् अस्ति, तस्य विषये इदानीं चिन्ता मास्तु। केवलम् एतदेव स्मरन्तु, स्त्रीलिङ्गरूपेषु कुत्रचित् नकारः दृश्यते, कुत्रचित् नकारः न दृश्यते। प्रसरन्ति इत्यत्र नकारः दृश्यते, कुर्वती इत्यत्र कुर्वन्ति इति नास्ति, कुर्वती। स्पष्टं? पुल्लिङ्गे पुत्रः कुर्वन् आसीत्, स्त्रीलिङ्गे पुत्री कुर्वती आसीत्, पत्नी पुत्री किमपि चिन्तयन्तु। स्पष्टं? यदि कुर्वती इति स्पष्टं चेत् तृतीयवाक्ये किं भवति? अत्र अवदत्, क्षम्यताम्, अत्र सम्भाषणं कुर्वत्योः तयोः समीपं गन्तुम् उद्युक्तः च। इदानीं किं भवति? अत्र तयोः समीपं गन्तुं भोजराजः उद्युक्तः। उद्युक्तः इत्युक्ते he was prepared to move. उद्युक्तः, he started to move. गन्तुम् उद्युक्तः। कः? भोजराजः। समीपं, कस्य समीपं? कयोः समीपं? तयोः। तर्हि ते के? पत्नी, पत्न्याः सखी। तयोः समीपं गन्तुम् उद्युक्तः भोजराजः।
कीदृशोः तयोः कीदृश्योः तयोः तर्हि कुर्वती सम्भाषणं कुर्वत्योः सम्भाषणमनन्तरं तर्हि कुर्वती पत्नी सखी खलु तर्हि पत्नी कुर्वती आसीत् कुर्वती इति एकवचनं सम्भाषणं कुर्वत्यौ नद्यौ सत्यं सम्भाषणं कुर्वत्यौ पत्नी सखी च इति वक्तुं शक्नुमः तर्हि कुर्वत्योः नद्योः तयोः कुर्वत्योः समीपं गन्तुं तर्हि चिन्तयन्तु तयोः इति किमस्ति अत्र तयोः इति कीदृशं पदं लेट्स् स्टेप् बैक् का विभक्तिः अत्र अस्य वाक्यस्य अर्थः स्पष्टं वा सम्भाषणं कुर्वत्योः तयोः समीपं गन्तुम् उद्युक्तः च अस्य वाक्ये क्रियापदं किं कर्ता कः लेट्स् स्टेप् बैक् ऑल द वे गौरंग महोदय अस्मिन् वाक्ये क्रियापदं किम् गन्तुं न गन्तुं तुमुन् प्रत्यान्त क्रियापदं न भवति कदापि पठितुम् इच्छामि गन्तुं तुमुन् प्रत्यान्त गन्तुं क्रियापदं नास्ति क्रियां सूचयति किन्तु साक्षात् तिङन्तपदं नास्ति अस्ति उद्युक्तः आसीत् आसीत् यद्यपि अत्र नास्ति वाक्ये साक्षात् दत्तं नास्ति क्रियापदम् अत्र आसीत् कर्ता कः सः सः कः भोजराजः आम् भोजराजः यद्यपि अत्र उक्तं नास्ति पूर्वस्मिन् वाक्ये किम् अस्ति तदा भोजराजः सूचनां विना एव अन्तःपुरं प्राविशत् सः एव भोजराजः गन्तुम् उद्युक्तः च किं सूचयति पूर्वस्मिन् वाक्ये यः कर्ता सः एव कर्ता अत्रापि स्पष्टम् भोजराजः गन्तुम् उद्युक्तः तर्हि उद्युक्तः इति विशेषणं कस्य भोजराजस्य उद्युक्तः भोजराजः किम् उद्युक्तः गन्तुम् उद्युक्तः उद्युक्तो इस् he was starting okay यथा उद्योगः उद्युक्तः तर्हि किम् उद्युक्तः गन्तुम् उद्युक्तः कुत्र समीपं कयोः समीपं तयोः तयोः कयोः कुर्वत्योः तयोः कुर्वत्योः नदीनद्योः किं कुर्वत्योः सम्भाषणं कुर्वत्योः तत्र न कोऽपि क्लेशः स्पष्टम् But when you look at the first sentence, right, Bhojarajah Dharanagaram Prashasana Asit. So here we figured out the karta by the question Kim. क्रियापदं किं प्रथमं सोपानं सर्वत्र so क्रियापदं किम् आसीत् Kim कः आसीत् कः आसीत् भोजराजः आसीत् कीदृशः भोजराजः प्रशासन् भोजराजः अत्रापि सः एव प्रश्नः क्रियापदं किम् Oh, kaha asit. Okay, so the second asit which is missing is the actual kriyapadam. Right, because he gave this sentence as separate, right? भोजराजः सूचनां विनैव अन्तःपुरं प्राविशत् सम्भाषणं कुर्वत्योः तयोः समीपं गन्तुम् उद्युक्तः च तर्हि एतत् सर्वं पूर्वस्मिन् वाक्ये यः कर्ता अस्ति तस्य एव विषये उक्तमस्ति अत्रापि स्पष्टम् अग्रिमे वाक्ये अत्र क्रियापदं किम् अत्र तु दत्तमस्ति साक्षात् अवदत् so here there is slight more trick अवदत् किम् अवदत् मूर्खराज आगम्यताम् तर्हि अत्र कर्ता कः का अवदत् कः अवदत् महाराज्ञी अवदत् कीदृशी महाराज्ञी शिष्टाचारदक्षा महाराज्ञी शिष्टाचारदक्षा इत्युक्ते दक्ष इत्युक्ते someone who is careful about कस्य विषये दक्षः शिष्टाचारस्य विषये formalities all protocols formalities proper manners etiquettes very nice किमर्थमत्र उक्तमस्ति शिष्टाचारदक्षा so where later the question appears in Maharaja's mind right
यद्यपि सा पतिव्रता, यद्यपि सा शिष्टाचारदक्षा, किमर्थं मां प्रति सा एतावत् अपमानयुक्तं वाक्यम् उक्तवती इति प्रश्नः अग्रे आगच्छति। तर्हि शिष्टाचारदक्षा महाराज्ञी अवदत् इति अस्ति। तस्मात् पूर्वं किं महाराज्ञी दृष्ट्वा, कदा उक्तवती महाराज्ञी एतद् वाक्यं? दृष्ट्वा। त्वा प्रत्ययं किञ्चित् समयस्य विषये सूचनां करोति। एकां क्रियां समाप्य द्वितीयायाः क्रियायाः आरम्भः भवति चेत् त्वा प्रत्ययः खलु। बालकः विद्यालयं गत्वा पठनं करोति, पठति, युगपत् नास्ति। त्वा प्रत्ययस्य प्रयोगः कदा भवति? क्रियाद्वयं, प्रथमायाः क्रियायाः समाप्तिः, द्वितीयायाः क्रियायाः आरम्भः, तस्यां दशायां त्वा प्रत्ययः। अहं खादित्वा दूरदर्शनं पश्यामि, खादनं समापयामि, तदनन्तरं दूरदर्शनं पश्यामि। अहं खादन् दूरदर्शनं पश्यामि इत्युक्ते युगपत् अहं खादामि, पश्यामि च। स्पष्टं? तर्हि अत्र दृष्ट्वा इति उक्तमस्ति। तेन किं सूचितम्? अत्र महाराज्ञी किञ्चित् दृष्टवती, तदनन्तरं किञ्चित् उक्तवती। तर्हि किं दृष्टवती सा? कं दृष्ट्वा? तं दृष्ट्वा। तं कम्? अगच्छन्तम्। न न न न, तम् इत्यनेन किं सूचितं? तम् इति कीदृश? भोजराजः खलु। सः भोजराजः तं दृष्ट्वा। कीदृशः सः? आगच्छन् सः। यदि प्रथमा विभक्त्यां वदामि चेत् सः आगच्छन् अस्ति। आगच्छन्तं तं दृष्ट्वा अन्यत् किञ्चित् भवति। स्पष्टम्? आगच्छन् इति विशेषणं सः इत्यस्य, तस्यैव द्वितीया विभक्त्यां किं भवति? आगच्छन्तं तं दृष्ट्वा अन्यत् किमपि भवति। तर्हि यत्र यत्र कर्ता चलति तत्र एव विशेषणमपि चलति। विशेषानुगुणं दूरात् एव इत्युक्ते फ्रॉम अ डिस्टेंस। दूरात्, so these are sandhi. सन्धि, आमां, दूरादेव, दूरात् एव, दूरादेव, आमां, दूरात् एव, फ्रॉम अ लॉन्ग डिस्टेंस ओनली, दूरात् एव। तर्हि अत्र तम् इत्यस्य विशेषणम् आगच्छन्तं, तम् इति द्वितीया विभक्ति एकवचनरूपं, तथैव आगच्छन्तम् इति द्वितीया विभक्ति एकवचनरूपं। So the difference here is तम् आगच्छन्तम् इति साक्षात् यथा पूर्वस्मिन् वाक्ये किम् अभवत्? किञ्चित् क्रियापदमस्ति, तस्य कश्चन कर्ता, तस्य कर्तुः विशेषणं शत्रुन्तपदमस्ति खलु। अत्र तादृशं नास्ति। तम् इति उक्तम्, अत्र तम् इत्यनेन यः कर्ता सूचितः सः किञ्चित् कार्यं न करोति अत्र एतस्मिन् वाक्ये, किन्तु सः तु अस्ति एव। तस्य विशेषणम् अस्ति आगच्छन्। कीदृशः सः? आगच्छन् सः। तर्हि आगच्छन्तं तं दृष्ट्वा इत्यत्रापि शत्रुन्त प्रत्ययस्य प्रयोगः भवति। शत्रुन्त इति सर्वत्र उक्तवान् अहं। तर्हि स्थूलाक्षरैः यानि पदानि दत्तानि तानि पदानि शत्रुन्त प्रत्ययन्तानि। तर्हि अत्र शत्रुनाम्ना कश्चन प्रत्ययः, शत्रु तृ ऋकारः, न तु शत्रु, न तु शत्रु। तर्हि अत्र तृ ऋकारान्त, शत्रु। स्पष्टम्? एतावत् बहु किञ्चित् अत्र उक्तमस्ति। अग्रिमे वाक्ये अपमानितः महाराजः प्रतिनिवृत्तः आसीत् खलु। आसीत् नास्ति अत्र दत्तं वाक्ये साक्षात्, किन्तु अस्माभिः चिन्तव्यम्। अपमानितः महाराजः प्रतिनिवृत्तः, तर्हि कीदृशः महाराजः? अपमानितः प्रतिनिवृत्तः आसीत्। तस्यैव अन्यत् विशेषणं क्रुध्यन्। क्रुद्ध धातुः क्रोधः, क्रुद्ध धातुः क्रोधः, क्रुध्यन्, क्रुध्यति, क्रुध्यन्। कीदृशः महाराजः? क्रुध्यन्, यथा प्रशासन् अत्र क्रुध्यन्। स्पष्टम्? अत्र यकार मध्ये आगच्छति गणानुगुणं। कस्मिन् गणे अयं धातुः तं दृष्ट्वा तत्र मध्ये यकारः आगच्छति, तस्य विषये चिन्ता मास्तु।
क्रुध्यति भवति खलु प्रथमा विभक्ति प्रथम पुरुष एकवचन लट् लकार क्रुध्यति तर्हि तत्र क्रुध्यन् इति भवति स्पष्टं तथैव अग्रिमे वाक्ये पतिव्रतायाः पत्न्याः व्यवहारमेव चिन्तयन् तस्याः वाक्यमेव स्मरन् सः खिन्नः जातः आसीत् सः आसीत् कीदृशः सः स्मरन् सः पुनः कीदृशः सः चिन्तयन् सः सः एव एकमेव सः अत्र बह्व्यः क्रियाः आम् सः आसीत् सः स्मरन् सः चिन्तयन् किं स्मरन् वाक्यं स्मरन् किं चिन्तयन् व्यवहारं चिन्तयन् सो शत्रुन्त विशेषणम् एकमेव अस्ति इति नियमः नास्ति बहूनि पदानि आगन्तुं शक्नोति स्पष्टम् एतावत् तर्हि अग्रेपि तथा तादृशमेव तिष्ठन् सः वदन् सः स्वागतीकृतवान् सन्तः के सन्तः पंडिताः सन्तः प्राविशन् तथैव आगच्छन्तं कालिदासं दृष्ट्वा यथा तम् आगच्छन्तं तं दृष्ट्वा आगच्छन्तं कालिदासं दृष्ट्वा तथैव अग्रे अपि प्रयोगः तादृशः तर्हि भगवद्गीतायाः श्लोकः तस्य विषये अहं प्रेषितवान् खलु तत्रापि सः एव अयमेव विषयः तत् एकवारं दृष्ट्वा समापयामः chapter 5 verse 7 I think 7 and 8 or 8 and 9 I think 8 and 9 yeah it has a lot of तस्य नैव किंचित् करोमि इति युक्तः मन्ये तत्त्ववित् पश्यन् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् is like blabbering visrajan is to give grannan to hold unmishan close open nimishan close eyes okay atra arthani api dattani khalo nimishan closing the eyes unmishan opening the eyes grannan accepting visrajan giving up pralapan talking shwasan breathing swapan sleeping gachan moving that we know ashnan eating jigran smelling jigran is smelling not tasting sprashan touching shrunvan hearing pashyan seeing etat sarvam kurvan कः उन्मिषन्नपि इंद्रियाणि इंद्रियार्थेषु वर्तन्ते इति धारयन् युक्तः युक्त is योगः युक्तः one who has योगः सः युक्तः नैव किंचित् करोमि अहं नैव किंचित् करोमि एतत् युक्तः मन्येत तत्त्ववित् न तु केवलं युक्तः तत्त्ववित् तत्त्वं जानाति किं तत्त्वम् अहं ब्रह्मास्मि इति तत्त्वं जानाति सः तत्त्ववित् युक्तः मन्येत तर्हि युक्तः तस्य विशेषणानि एतानि कीदृशः युक्तः पश्यन् शृण्वन् सर्वम् यत्र स्पष्टम् एतत् सर्वं कृत्वा अपि सः किं चिन्तयति इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते अहं न किंचिदपि करोमि मम इन्द्रियाणि कानि इन्द्रियाणि चक्षुः जिह्वा श्रोत्रेन्द्रियाणि त्वक् खलु एतानि मम इन्द्रियाणि वर्तन्ते इत्युक्ते व्यवहारं कुर्वन्ति कुत्र इन्द्रियार्थेषु इन्द्रियार्थ इत्युक्ते विषयाः for the indriyas no indriyartha is the subject matter of indriyas where indriyas karyam kurvanti indriyartha ityukte vishayaha indriyartheshu means in the field of experience indriyani senses vartante vyavaharam kurvanti aham na kimchidapi karomi yada aham pashyami aham na pashyami mama chakshundriyani chakshundriye pashyantah क्षम्यतां तावदेव so if something is being seen I'm not seeing anything I'm only a witness my eyes are seeing something is heard my ears are hearing I'm not hearing anything that is his understanding I'm only a witness sarvam
This is all the play of Maya among the Prakriti. I have nothing to do with it. That is his understanding. So this has to be carefully understood, obviously. Otherwise, your family will beat you up. Okay. तर्हि अत्र शत्रन्त पदानि बहूनि सन्ति. धारयन् इत्यपि. So एतद् धारयन् इत्युक्ते holding, bearing that, this thought, इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन्, convinced दत्तमस्ति. युक्तः नैव किंचित् करोमि इति मन्येत्. कीदृशयुक्तः तत्त्ववित्. There are good examples here. बहुत्र आगच्छति. शत्रन्त प्रत्ययानि बहुत्र दृश्यन्ते. अस्तु. अस्ति वा प्रश्नः कश्चित्? नो चेत् अयमेव विषयः आत्मनेपदधातूनां विषये शानच प्रत्ययः उपयुज्यते. If the dhatu is parasmaipada dhatu, then shatru pratyaya. Atmanepada dhatu asti chet shanach pratyaya. अग्रिमे अध्याये नूतन विषय नास्ति. केवलम् आत्मनेपद धातूनां विषये कः प्रत्ययः उपयुज्यते, तस्य तयोः तेषां रूपाणि कीदृशानि भवन्ति इत्यस्य विषये एव दत्तमस्ति. तं दृष्ट्वा समापयितुं शक्नुमः अग्रिमायां कक्षायां. तर्हि शत्र प्रत्ययस्य विषये स्पष्टता अस्ति इति मन्ये. समापयामः. अस्तु. तर्हि अन्तिमां प्रार्थनां करोतु. कः करोति? ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओम्. श्री गुरुभ्यो नमः. हरिः ओम्. हरिः ओम्. नमः सर्वेभ्यः. पुनर्मिलामः. धन्यवादाः. धन्यवादः महोदय.